नमस्ते। अथ चतुर्दशोऽध्यायः गुणत्रय विभाग योगः। परं भूय प्रवक्ष्यामि ज्ञानानां ज्ञानमुत्तमं यद् ज्ञात्वा मुनयः सर्वे परां सिद्धिमिदो गताः। इदं ज्ञानमुपाश्रित्य मम साधर्म्यमागताः। सर्गे अपि नोपजायन्ते प्रलये न वदन्ति च। मम यो निर्महत् ब्रह्म तस्मिन् गर्भं ददाम्यहं। सम्भवः सर्वभूतानां ततो भवति भारत। सर्वयोनिषु कौन्तेय मूर्तयः सम्भवन्ति याः। तासां ब्रह्म महद्योनिरहं बीजप्रदप्पित। सत्त्वं रजस्तम इति गुणा प्रकृतिसम्भवाः। निवत्नन्ति महाबाहो देहे देहिनमव्ययम्। तत्र सत्त्वं निर्मलत्वाद् प्रकाशगमनामयम्। सुखसङ्गेन वत्नादि ज्ञानसङ्गेन चानख। रजोरागात्मगं वित्ति तृष्णासङ्गसमुद्भवं। तन्निवत्नाति कौन्तेय कर्मसङ्गेन देहिनम्। तमसत्त्वज्ञानजं वित्ति मोहनं सर्वदेहिनं। प्रमादालस्य निद्राभिः तन्निवत्नाति भारत। सत्त्वं सुखे सञ्जयति रजकर्मणि भारत। ज्ञानमावृत्य तु तमः प्रमादे सञ्जयत्युत। रजस्तमश्चाभिभूय सत्त्वं भवति भारत। रजस्सत्त्वं तमश्चैव तमस्सत्त्वं रजस्तथा। सर्वद्वारेषु देहे अस्मिन् प्रकाशोपजायते। ज्ञानं यदा तदा विद्या विवृत्तं सत्त्वमित्युत। लोभप्रवृत्तिरारम्भः कर्मणामशमस्पृह। रजस्येतानि जायन्ते विवृत्ते कुरुनन्दन विवृत्ते भरतर्षभ। अप्रकाशोऽप्रवृत्तिश्च प्रमादो मोह एव च। तमस्येतानि जायन्ते विवृत्ते कुरुनन्दन। यदा सत्त्वे प्रवृत्ते तु प्रलयं यादि देहभृत। तदुत्तमं विदां लोकानमलान् प्रतिपद्यते। रजसि प्रलयं गत्वा कर्मसङ्गिषु जायते। तदा प्रलीनस्तमसि मूढयोनिषु जायते। कर्मणः सुकृतस्याहु सात्विकं निर्मलं फलं। रजसस्तु फलं दुःखम् अज्ञानं तमसः फलम्। सत्त्वा सञ्जायते ज्ञानं रजसो लोभ एव च। प्रमादमोहौ तमसो भवतो अज्ञानमेव च। ऊर्ध्वं गच्छन्ति सत्त्वस्तमध्ये तिष्ठन्ति राजसाः। जगन्यगुणवृत्तिस्ततो गच्छन्ति तामसाः। न अन्यं गुणेभ्यः कर्तारं यदा दृष्टान्युपश्यति। गुणेभ्यश्च परं वेति मद्भावं सौ अधिगच्छति। गुणानेतानतीत्य त्रीन् देहि देह समुद्भवान्। जन्ममृत्युजरा दुःखै विबन्धम् अमृतो अश्नुते। अर्जुन उवाच कैलिङ्गै श्रृङ्गुणानेतानतीतो भवति प्रभो। किमाचारः कथं चेदान् त्रिङ्गुणानति वर्तते। श्रीभगवानुवाच प्रकाशं च प्रवृत्तिं च मोहमेव च पाण्डव। न द्वेष्टि सम्प्रवृत्तानि न निवृत्तानि कर्षति। उदासीनवतासीनो गुणेर्यो न विचाल्यते। गुणावर्तन्त इत्येव योऽवतिष्ठन्ति नेङ्गते। समदुःखस्सुखस्वस्थः समलोष्टाश्मकाञ्चनः। तुल्यप्रियाप्रियो धीरः तुल्यनिन्दात्मसंस्तुतिः। मानापमानयोस्तुल्यः तुल्यो मित्रारिपक्षयोः। सर्वारम्भपरित्यागी गुणातीतः स उच्यते। स गुणासमतीत्येतान् ब्रह्मभूयाय कल्पते। मां चायो अव्यभिचारेण भक्तियोगेन सेवते। स गुणासमतीत्येतान् ब्रह्मभूयाय कल्पते। ब्रह्मणो हि प्रतिष्ठाहम् अमृतस्य व्ययस्य च शाश्वतस्य च धर्मस्य सुखस्यैकान्तिकस्य च। ॐ इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे गुणत्रयविभागयोगो नाम चतुर्दशोऽध्यायः। हरि ओं तत्सत् हरि ओं तत्सत् हरि ओं तत्सत्। थैंक यू।